दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। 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 दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। दधिशङ्खतुषाराभं क्षीरोदाडवसम्भवं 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 नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। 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 दधिशङ्खतुषाराभं क्षीरोदाळवसम्भवं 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 नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। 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 जो दधि शंख तथा हिम के समान आभा वाले क्षीर समुद्र से प्रादुर्भूत भगवान शंकर के शिरोभूषण तथा अमृत स्वरूप हैं, उन चंद्रमा को मैं नमस्कार करती हूँ।